श्री महालक्ष्मी स्तोत्रं महेन्द्र कृतं। महेन्द्र उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नाढ्यायै नमो नमः। सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सस्याधिष्ठातृदेव्यै च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये। गृहलक्ष्मीश्च गृहीणां गेहे च गृहदेवता। सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणा परायणा। क्रोधाहिंसा वर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्या प्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसारकम्। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाष्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वा या युक्तः स बान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। स्तनन्धयानां त्वं माता शिशूनां शैशवे यथा। तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः। त्यक्तस्तनो मातृहीनः स चेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्ना स्वरूपा त्वं मे प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि पुत्रान् मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितम्। सर्वाधिकारमेवं वै प्रभावां च प्रतापकम्। जयं पराक्रमं युद्धे परमैश्वर्यमैव च। इत्युक्त्वा तु महेन्द्रश्च स
सर्वैः सुरगणैः सह ननामासाश्रुनेत्रोऽयम् मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारम् सुरार्थे च पुनः पुनः देवीभ्यश्च वरं दत्त्वा पुष्पमालां मनोहराम् केशवाय ददौ लक्ष्मीः सन्तुष्टासुरसंसदि ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययौ हरेः क्रोडम् हृष्टा क्षीरोदशायिनः ययातुस्तौ स्वस्वगृहम् ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5,00,000 जपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम् सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्ते महापुराणे द्वितीये प्रकृतिखण्डे नारद नारायण संवादे 39 महेन्द्रकृत श्रीमहालक्ष्मी स्तोत्र